समुचित उच्च साथी जी का आत्मा पर ठाढ़ होकर हुनकर स्वागत करी और ओकर बाद सब गोटे जाकर पंडाल में वैसी एहिठाम एगो ठाढ़ छी, तिनको सबसँ निवेदन जे पंडाल में चलि जाए। ताले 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 तालियों बजाओ। सब गोटे अपन अपन स्थान बैस जाए। पतिगुं हवामहे प्रियाणां च प्रियपतिगुं हवामहे निधीनां च निधिपतिगुं हवामहे वसोऽहमन अहं जानः गर्भधं मतमन्त्रार्थ सबला सन्तो पूर्णा सन्त मनोर्थ शत्रूणां बुद्धिनाशः मित्राणां उदयस्तव हरिः ॐ माः स्वस्ति न इन्द्रो वृद्धशर्वाः स्वस्ति नः।